गरर्गरदमादामा सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वे वाचस्पतिरुदारदेः अग्रणे ग्रामणे श्रीमान् न्यायो नेता समीरणः सहस्रमोद्धा विश्वात्मा सहस्राक्षा सहस्रपात् यावत्तनो निवृतात्मा संवृतः संभ्रमद्नः हस्संवत्तकावग्निर्लाधरणीधरः सुप्रसादप्रसन्नात्मा विश्वभव्यवः सत्कर्ता सकृता साधो जह्नान्नारायणान्तनः असंख्येयो प्रमेयात्मा विशिष्टशिष्टकृत्यजिः सिद्धार्था सिद्धसङ्कल्प सिद्धतः सिद्धसाधनः वृषाहि वृषभो विष्णु वृषभोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजोद्धरा वाग्मे महेन्द्रो वदतो वसुः नैकरूपो बृहद्रूप शिवभिष्टप्रकाशनः ओजत्तेजोद्यतरप्रकाशांशुर्भास्करादितिः अमृतांशुद्भवो भानो शशिबिन्दस्सुरेश्वरः औषधं जगतस्सेतो सत्यधर्मपराक्रमः भूतभव्यभवन्नादा पवनः पावनाननः कामः कामकान्ता कामः कामप्रदप्रभुः युगादेरद्युगावरतो नैकमाया महाशनः अदृश्यो व्यक्तरूपश्च सहस्राजितनन्तजित् इष्टाविशिष्टशिष्टेष्ट शिकुण्डीनहुषावृषः क्रोधः क्रोधकर्ता विश्वबाहो महीधरः अच्युतप्रति